नमस्कारः प्रियाणि मित्राणि। पूर्वस्मिन् पाठे सामान्यतया संस्कृतव्यवहारः कथं कर्तव्यः इति विषयान् वयम् अवगतवन्तः आस्म। अस्मिन् पाठे कांश्चन व्याकरण अंशान् अवगमिष्यामः। तत्र मुख्यभूताः अंशाः यथा व्यवहारज्ञानं कथं भवति, वचनज्ञानं कथं भवति, लिङ्गज्ञानं कथं भवति, पुरुषज्ञानं कथं भवति, धातुज्ञानं च कथं भवति, एवञ्च धातुप्रकारज्ञानं, धातवः कति प्रकारकाः वर्तन्ते इति अवगमिष्यामः, कारकज्ञानं वयम् अवगमिष्यामः, एवञ्च वाक्यरचना कथं संस्कृतेन कर्तव्या इति वयम् अवगमिष्यामः, पुनः प्रत्ययज्ञानं, प्रत्ययाः कति प्रकारकाः तेषाम् अपि वयं ज्ञानं प्राप्स्यामः, अन्ते वयम् उपसंहारं द्रक्ष्यामः। तत्र व्यवहारज्ञानं किम्? वयं जानीमः सहजतया अयं विषयः अस्माभिः ज्ञातः भवति, कापि भाषा व्यवहारेणैव आयाति। यदि वयं व्यवहारं न जानीमः तर्हि भाषा आगन्तुं नार्हति। नाम भाषाम् अधिगन्तुम् अस्माभिः व्यवहारः कर्तव्यः, नाम भाषा व्यवहारेणैव आयाति इति मुख्यः नियमः। तर्हि व्यवहारः कथं भवेत्? यदि भाषाम् अनुवादमाध्यमेन वयं पाठयामः तर्हि व्यवहारः कदापि आगन्तुं नार्हति। अवश्यम् अस्माभिः सर्वैरपि अयं विषयः अवगन्तव्यः प्रत्यक्षविधिना पाठः, महत्वपूर्णः विषयः। नाम प्रत्यक्षविधिना यदा पाठनं वयं कुर्मः, प्रत्यक्षविधिना पाठनं कथं कर्तुं शक्नुमः? वस्तूनां दर्शनपूर्वकं पाठनं यदा कुर्मः, नाम यदि हस्तः पाठनीयः तर्हि हस्तः दर्शनीयः, यदि सङ्गणकं पाठनीयं तर्हि सङ्गणकं दर्शयामः, एवं यदि वस्तुप्रदर्शनपूर्वकं वयं पाठनं कुर्मः तर्हि प्रत्यक्षविधिना पाठनं कुर्मः तर्हि अवश्यं संस्कृतम् आगन्तुम् अर्हति, नो चेत् संस्कृतव्यवहारः भवितुं नार्हति इति अवश्यम् अवगन्तव्यं भवति। एवञ्च सम्भाषणपद्धतिः महत्वपूर्णा, नाम यत्किमपि वयं पाठयामः तत् सम्भाषणद्वारा दर्शयामः। इत्युक्ते यथा अहं लघु लघु व्यवहारम् इदानीं दर्शयामि, मम नाम परमेशः, भवतः नाम किं? मम नाम परमेशः, भवतः नाम किं? पुल्लिङ्गे। इदानीं स्त्रीलिङ्गे, मम नाम सीता, मम नाम सीता, भवत्याः नाम किम्? प्रत्यक्षविधिना, दर्शनपूर्वकम्। यदि सः इति पदं पाठनीयं, सः कः? सः दण्डदीपः, सः दण्डदीपः, सः दण्डदीपः, सः कः? सः दण्डदीपः। एवं नाम प्रत्यक्ष सम्भाषणपद्धत्या व्यवहारं कृत्वा उन्नतः वामनः दर्शयित्वा यदा पाठयामः, सम्भाषणविधिना पाठयामः, व्यवहारं कृत्वा पाठयामः, तदा संस्कृतं व्यवहारे आगमिष्यति, नो चेत् व्यवहारे न आगमिष्यति। अतः व्यवहारः अनिवार्यः अस्ति, संस्कृतेन व्यवहारः अत्यन्तम् अनिवार्यः, अत्यन्तम् अनुकरणीयः भवति। अनन्तरं भवति, यावत्पर्यन्तं व्यवहारः न भवति तावत्पर्यन्तं कदापि भाषादिगमः भवितुं नार्हति। पश्यन्तु, संस्कृतस्य व्याकरणज्ञानं बहु अस्ति, शास्त्रज्ञानम् अत्यधिकमस्ति, किन्तु व्यवहारज्ञानम् अपि भवेत् इति नास्ति। किमर्थम् इति वदामि, यदा व्यवहारज्ञानं तदा एव भवति यदा वयं संस्कृतेन वक्तुं शक्नुयामः इति अवगन्तव्यम्। नाम यदा वयं संस्कृतेन वदिष्यामः तदा एव व्यवहारज्ञानं भवितुमर्हति। भवान् किं करोति? भवान् कुत्र वसति? भवतः नाम किम्? नाम प्रश्नान् कुर्मः, भवतः कति भ्रातरः? भवतः ग्रामः कुत्र? नाम एवं प्रश्नपूर्वकं यदा वयं ज्ञानम् अर्जयामः तदा संस्कृतज्ञानं भवितुमर्हति, व्यवहारं वयं संस्कृतस्य कर्तुं शक्नुमः, नो चेत् कर्तुं न प्रभवामः, न कर्तुं शक्नुमः। अनन्तरमस्ति व्यवहारः महत्वभूतः, एतद् अवगन्तव्यम् अवश्यम्।
यावत् पर्यन्तं वयं व्यवहारं न कुर्मः संस्कृतेन तावत् पर्यन्तं कार्यं साधयितुं न शक्नुमः। अतः अस्माभिः व्यवहारः कर्तव्यः, संस्कृतेन वक्तुम् आरम्भः कर्तव्यः, लघु लघु वाक्यानि वक्तव्यानि, यथा अहम् उक्तवान् वाक्यानां रचना कर्तव्या, प्रश्नः कर्तव्या, अस्य संस्कृतं किम्, एतदस्ति तर्हि अस्य संस्कृतं किम्, यम् अस्ति तर्हि अस्याः संस्कृतं किम्, यम् अस्ति तर्हि अस्याः संस्कृतं किम्, मुखम् अस्ति तर्हि मुखस्य संस्कृतं किम्। प्रत्येकं पदस्य अस्माभिः सन्देहः भवेत्, संस्कृतं किम्। अहं सत्यं कथयामि, बहून् शब्दान् वयं संस्कृतेन अस्माकं मातृभाषया व्यवहरन्तः स्मः। नाम वयं चिन्तयन्तः भवामः, वयं तु हिन्द्या वदन्तः स्मः, अन्यभाषया वदन्तः स्मः, किन्तु संस्कृतस्य बहूनि पदानि तत्रापि भवन्ति, अस्माकं ज्ञानं नास्ति, तद् अस्माभिः अवगन्तव्यं। किं संस्कृतपदं तु नास्ति, संस्कृतम् अवश्यम् अचिरमेव वयम् अस्माकं व्यवहारे आनेतुं शक्नुमः। दशदिनानि यदि कश्चन निरन्तर अभ्यासं करोति संस्कृतम् आनेतुं शक्नोति, किञ्चित् तेन अधिकतया परिश्रमः करणीयः स्यात्। संस्कृतस्य व्यवहारं कर्तुं कानिचन व्यवहारिकपदानि वयं परिशीलयामः, सहजतया संस्कृतव्यवहारं वयं कर्तुं प्रभवामः। यथा नमस्कारः, नमस्कारः, एवं वयं व्यवहारं कर्तुं शक्नुमः। कथमस्ति, कथमस्ति, स्वस्थः अस्मि। कथमस्ति, आनन्दितः अस्मि। कथमस्ति, उत्तमः अस्मि। कथमस्ति, सम्यक् अस्मि। एवं कथमस्ति इत्येव पदेन, इत्यनेन पदेन वयं बहु व्यवहरितुं शक्नुमः। सहजतया गमनकाले सर्वान् पृच्छामः, कथमस्ति, सम्यक् अस्ति वा, एवं लघु लघु व्यवहारिकपदानि। एवमेव सुप्रभातं, प्रातःकाले वयं मिलामः तदा वदामः सुप्रभातं। सरलतया व्यवहारे एतानि पदानि वयम् आनयामः, अस्माकं व्यवहारे आनयामः, तदा संस्कृतेन वयं व्यवहरितुं शक्नुमः। शुभरात्रि, सायङ्काले मिलामः, इतः परं मेलनं नास्ति, शुभरात्रि, एवं व्यवहारं कुर्मः, शुभरात्रिः। एवमेव वयं बहूनि पदानि व्यवहरितुं शक्नुमः, यथा वयम् एकं पदं बहुधा वदामः, मास्तु, भोजनम् अधिकं कृतवान्, मास्तु, अस्तु, अस्तु, लघु लघु पदानि रटनीयानि, अस्माकं व्यवहारे, अस्माकं स्वभावे तानि पदानि आनेतव्यानि। शुभकामना, आशीर्वादः, आयुष्मान् भव, कश्चन प्रणामं करोति तर्हि आयुष्मान् भव, एवं लघु लघु वाक्यानि यदा आशीर्वादरूपेण पोषणरूपेण वयं वदामः, अवश्यं संस्कृतम् अस्माकं व्यवहारे, मुखे, व्यवहारे च आगन्तुम् अर्हति इति वयम् अवश्यम् अवगन्तुं शक्नुमः। इदानीं पश्यामः संस्कृतस्य रचना, व्याकरणसम्बद्धतां किञ्चित् पश्यामः। संस्कृते त्रीणि वचनानि भवन्ति, तानि च कानि कानि वचनानि, एकवचनम्, एकवचने यथा पश्यामः रामः, गणेशः, महेशः, एषः, एतत् एकवचनम्, एकवचनम् अस्ति। द्विवचने पश्यामः रामौ, गणेशौ, महेशौ, एतौ, एतत् द्विवचनमस्ति, द्विवचनं, संख्याद्वयं भविष्यति अत्र। एवमेव बहुवचनमस्ति, रामाः, गणेशाः, महेशाः, एते, एतद् बहुवचनमस्ति। बहुवचनमपि संस्कृते अस्ति, द्विवचनमपि संस्कृते अस्ति, एकवचनमपि अस्ति इति अवगन्तव्यम्। इदानीम् एकवचने अस्ति अहम् इति पदं, द्विवचने अस्ति आवाम् इति पदं, बहुवचने अस्ति वयम् इति पदम्। एकवचनं, द्विवचनं, बहुवचनं इति अवगन्तव्यम्। एवमेव रमाशब्दस्य मित्रशब्दस्यापि वयम् अवगन्तुं शक्नुमः। कथं? रमा, रमे, रमाः। रमा इति एकवचनं, रमे इति द्विवचनं, रमाः इति बहुवचनं। मित्रम् इति एकवचनं, मित्रे इति द्विवचनं, मित्राणि इति बहुवचनं। एवं कृत्वा वयम् अवगन्तुं शक्नुमः स्त्रीलिङ्गे, पुल्लिङ्गे, नपुंसकलिङ्गे च। त्रिषु लिङ्गेषु एकवचनं, द्विवचनं, बहुवचनं भवति। यथा मध्यमपुरुषः यथा भवति, तस्य एकवचनमस्ति त्वं, द्विवचनमस्ति युवां, बहुवचनमस्ति यूयम्। एवम् अवगन्तव्यम् अस्माभिः। लिङ्गम् अपि त्रिविधम्,
इत्युक्ते लिङ्गत्रयमस्ति संस्कृतभाषायाम्। एकं लिङ्गमस्ति पुल्लिङ्गं, द्वितीयमस्ति स्त्रीलिङ्गं, तृतीयमस्ति नपुंसकलिङ्गं। पुल्लिङ्गमस्ति रामः, गणेशः, महेशः, योगेशः, धर्मेशः, एतत् सर्वमस्ति जगदीशः, जयेशः, सत्यनारायणः, कैलाशः, योगेशः, एतत् सर्वं कीदृशमस्ति पुल्लिङ्गं। पलाशः, पङ्कजः, धनञ्जयः, प्रेमसिंहः, एतत् सर्वं कुत्र अस्ति? पुल्लिङ्गपदानि एतानि वर्तन्ते। पुनः वर्तन्ते स्त्रीलिङ्गपदानि। स्त्रीलिङ्गपदानि कानि भवन्ति? यथा नदी, बालिका, मापिका, द्रोणी, एतानि पदानि वर्तन्ते स्त्रीलिङ्गपदानि। तर्हि पुल्लिङ्गपदानि अपि भवन्ति, स्त्रीलिङ्गपदानि भवन्ति, पुनः भवन्ति नपुंसकलिङ्गपदानि। यथा तत्, एतत्, फलं, जलं, नारिकेलम्, एतानि पदानि वर्तन्ते नपुंसकलिङ्गपदानि। तर्हि लिङ्गत्रयमस्ति, तत्रापि रूपाणि भवन्ति, एकवचनं, द्विवचनं, बहुवचनं भवत्येव। तदस्माभिः अङ्गतया एतत् अवगन्तव्यम्। एकवचनमपि अस्ति, द्विवचनमपि अस्ति, बहुवचनमपि अस्ति, नाम वचनत्रयं तत्र अस्माभिः अङ्गीकर्तुं शक्यम्। ततः परमस्ति पुरुषज्ञानम्, एतत् अस्माभिः अवश्यं कर्तव्यं। पुरुषज्ञानम्, एकः पुरुषः भवति प्रथमपुरुषः, प्रथमपुरुषः भवति, पुनः भवति मध्यमपुरुषः, पुनः अस्ति उत्तमपुरुषः। इदानीं किञ्चित् विवरणं प्राप्नुमः। उत्तमपुरुषः यः अस्ति, तत्र केवलम् एकमेव भवति, अहम्, आवां, वयम्। अहमिति एकवचनं, आवामिति द्विवचनं, वयमिति बहुवचनं। अत्र एकं विषयम् अवगच्छन्तु, जनः आत्मनः विषये कथं धारणां धारयति? अहम् उत्तमः इति वदति, अहम् उत्तमः। तर्हि अहम् उत्तमः एकवचनं, द्विवचनं, बहुवचनं। अहम्, आवां, वयम् इति उत्तमपुरुषः, एकवचने, द्विवचने, बहुवचने। मध्यमपुरुषे त्वं, युवां, यूयम्। यदि साम्ने यदि पुरतः कश्चन पुरुषः भवति, तर्हि वयं किं वदामः? भवान् मध्यमः, भवान् मध्यमपुरुषः। तर्हि मध्यमपुरुषे किं भवति? त्वं, युवां, यूयम्। मध्यमपुरुषे भवति त्वं, युवां, यूयम्। प्रथमपुरुषे अहम् उत्तमः, भवान् मध्यमः, यः नास्ति सः सामान्यः, प्रथमः, सः अन्यः इति वदामः। व्यवहारे एव वयं तथा वदामः। तर्हि सः भवति प्रथमपुरुषः, इत्युक्ते प्रथमपुरुषे सः आगच्छति। एकवारं प्रयोगान् वदामः। सः पुस्तकं पठति, तौ पुस्तकं पठतः, ते पुस्तकं पठन्ति, प्रथमपुरुषः। क्रियापदानि अपि प्रथमपुरुषस्य। मध्यमपुरुषे त्वं पुस्तकं पठसि, युवां पुस्तकं पठतः, यूयं पुस्तकं पठतः। अहं पुस्तकं पठामि, आवां पुस्तकं पठावः, वयं पुस्तकं पठामः। एवं व्यवहारः अस्माभिः एक प्रथमपुरुषे, मध्यमपुरुषे, उत्तमपुरुषे कर्तव्यः भवति। एवञ्च त्रयः पुरुषाः वर्तन्ते इति अस्माभिः अवगतमेव। पुनः क्रियः एव धातवः भवन्ति, वयं जानीमः। धातवः कति सन्ति इति यदा विचारयामः, तर्हि प्रायेण उपद्विसहस्राः धातवः वर्तन्ते। त्रिचत्वारिंशत् उत्तर नवदशशतं धातवः सन्ति। एते तु प्रायेण उपगणिताः धातवः, कथितः धातवः, किन्तु सन्, क्यच्, काम्यच्, क्यश्, क्यङ्, क्विप्, णिङ्, इयङ्, णिच्, यक्, आय्, यङ्, एते द्वादशसनादयः प्रत्ययाः सन्ति। एते प्रत्ययाः यदा सम्प्रक्ताः भवन्ति तदापि धातवः भवन्ति, एतेषामपि धातुसंज्ञा भवति। ते धातवः भवन्ति नामधातवः। पुनः केचन नामधातवः अपि सन्ति, अतः धातूनां संख्या भूयसी अस्ति, अथवा अनन्ताः धातवः सन्ति इति अस्माभिः अनुमातुं शक्यते। एवञ्च यथा पठति, इदानीं धातुप्रकारज्ञानं पदमाधारीकृत्य वयम् आदौ विचारयामः। तर्हि वयं जानीमः एव नाम कति प्रकारका धातवः। इदानीं ज्ञातवन्तः उपद्विसहस्रा धातवः, अनन्तावा धातवः, तेषां पदत्रयं भवति। तत्तु नियमेन अस्माभिः ज्ञायते। एकं भवति परस्मैपदी धातुः, तत्र भवन्ति भवति, पठति, लिखति, एते धातवः कीदृशाः वदन्ते?
परस्मैपदिनः धातवः। द्वितीयः क्रमः भवति आत्मनेपदिनः धातवः, यथा एधते, लज्जते, वर्धते, वर्तते, एते धातवः वर्तन्ते आत्मनेपदिनः धातवः। धातवः नाम परस्मैपदिनः धातवः, आत्मनेपदिनः धातवः, पुनश्च उभयपदिनः धातवः, यथा पचति पचते, याचति याचते, एते धातवः करोति कुरुते, एते धातवः वर्तन्ते उभयपदिनः। नाम यतः परस्मैपदिनः प्रत्ययः अपि आगच्छेयुः, आत्मनेपदिनः प्रत्ययः अपि आगच्छेयुः, ते धातवः भवन्ति उभयपदिनः धातवः। तर्हि सः भवति, तौ भवतः, ते भवन्ति, त्वं भवसि, युवां भवतः, यूयं भवथ, अहं भवामि, आवां भवावः, वयं भवामः, एवमेव प्रयोगः भवति, अन्यः प्रयोगः भवितुं नार्हति, यतः अयं धातुः केवलं परस्मैपदी धातुः वर्तते। द्वितीयं वर्तते एधते, वृक्षः एधते, वृक्षौ एधेते, वृक्षाः एधन्ते, एवं प्रयोगः भवति। भोजनं पचते, भोजनं पचेते, भोजनं पचन्ते, एवं माता भोजनं पचते, मातरौ भोजनं पचेते, मातरः भोजनं पचन्ते, एवं प्रयोगः कर्तुं शक्यते। भिक्षुकाः धनं याचते, भिक्षुकौ धनं याचेते, भिक्षुकाः धनं याचन्ते, एवं प्रयोगः भवितुमर्हति उभयपदिनः धातुः, उभयपदिनः धातोः। एवं च सः याचते, तौ सः याचति, तौ याचतः, ते याचन्ति इति परस्मैपदिनः। तर्हि अयं धातुः कीदृशः? उभयपदी धातुः अस्ति, उभयविधरूपाणि भवितुम् अर्हन्ति इति अस्माभिः अवगन्तव्यं भवति। एवञ्च पुनः धातवः त्रिधा भवन्ति, एकः प्रकारः अस्माभिः पदमाधारीकृत्य कृतः, द्वितीयः प्रकारः कृतः कर्मणः आधारेण, धातुज्ञानं कर्मणः आधारेण अपि करणीयः भवति। केचन धातवः भवन्ति सकर्मकः धातवः, सकर्मकः धातवः के भवन्ति? येषां कर्म पृथक्तया उच्यते, क्रियापदं पृथक्तया उच्यते, यथा बालकः पचति, बालकः कां पचति, अथवा बालकः किं पचति, बालकः ओदनं पचति। इदानीं दृष्टवन्तः वा किम् इति प्रश्नं कुर्मः, कां पचति, रोटिकां पचति, तर्हि किम् अथवा कां किं शब्दम् आधारीकृत्य यदा प्रश्नं कुर्मः तदा किमपि उत्तरं यदा आगच्छति तदा धातुः भवति सकर्मकः धातुः। नाम कर्म पृथक्तया भवति, धातुः पृथक्तया भवति, सः ग्रामं गच्छति, तर्हि गम धातुः कीदृशः वर्तते? सकर्मकधातुः। सः पुस्तकं पठति, किं पठति? पुस्तकं पठति, तर्हि पुस्तकं पठति पठधातुः कीदृशः वर्तते? सकर्मकधातुः। सः भोजनं करोति, तर्हि क्रीधातुः कीदृशः वर्तते? सकर्मकधातुः। सः पश्यति, सः किं पश्यति? सः चित्रं पश्यति, तर्हि दृश्यधातुः कीदृशः धातुः? सकर्मकधातुः। एतत् अवगन्तव्यम् अस्माभिः। सकर्मकः पुनः वर्तन्ते, द्वितीयः प्रकारः भवति अकर्मकः धातवः। अकर्मकः धातवः ते भवन्ति येषां धातूनां कर्म न भवति, यथा वयं विचारयामः सः लज्जते, सः किं लज्जते, उत्तरं किमपि आगच्छेत् न, लज्जते लज्जते, तद्भवति उत्तरं किमपि आगच्छति, किं भवति, तद्भवति, उत्तरं किमपि नागमिष्यति, तर्हि भूधातुः अकर्मकधातुः। लज्जते धातुः कीदृशः? अकर्मकधातुः, लज्जधातोः। एधते वृक्षः, एधते वृक्षः, किम् एधते, उत्तरम् आगच्छेत् न आगच्छेत्, तर्हि एधधातुः कीदृशः धातुः? अकर्मकः धातुः, यत्र कर्म भिन्नतया न भवेत्, यथा शेते, बालिका शेते, बालिका किं शेते, उत्तरम् आगमिष्यति न, का शेते, बालिका शेते, कर्तृपदरूपेण उत्तरम् आगच्छेत्, परन्तु किं काम् इति उत्तरम् आगच्छेत् न आगमिष्यति, कदापि उत्तरं भवितुमेव नार्हति। तर्हि तादृशाः धातवः कीदृशाः भवन्ति? अकर्मकाः धातवः इति अवगन्तव्यम्। पुनः अस्ति द्विकर्मकः धातवः, यत्र कर्मद्वयं भवति तत्र ते धातवः भवन्ति द्विकर्मकधातवः, यथा वामनः बलिं,
बामनः बलिं भिक्षां याचते। एकं कर्म वर्तते बामनः इति कर्मपदम्, एकं कर्मपदं वर्तते भिक्षाम् अथवा वसुधाम् इति। तर्हि वसुधामपि कर्मपदं द्वयं, यत्र कर्मपदं द्वयं भवति ते धातवः भवन्ति द्विकर्मकधातवः, केचन परिगणितः धातवः इव सन्ति। तत्र सक सबन्धना तत्र निबन्ध अर्थनिबन्धना इयं संज्ञा इति उच्यते। नाम तेषु अर्थेषु द्वादशधातवः वर्तन्ते, तेषु अर्थेषु नाम द्विकर्मकधातवः ये वर्तन्ते तेषु अर्थेषु एकेपि धातवः उपयुज्यन्ते, ते सर्वेपि धातवः द्विकर्मकधातवः भवन्ति। तर्हि एते एव परिगणिताः धातवः एव, षोडशधातवः एव परिगणिताः ये धातवः सन्ति ते धातवः एव द्विकर्मकधातवः, अन्ये धातवः द्विकर्मकधातवः न भवन्ति इति अवगन्तव्यं भवति। कारकाणि कानि इति प्रश्नः क्वचित् भवति अस्माकं व्यवहारनिमित्तं। तर्हि प्रथमं कारकं भवति कर्ता, कर्ता इति। द्वितीयमस्ति कर्म इति। तृतीयमस्ति करणम् इति। चतुर्थमस्ति सम्प्रदानम् इति। पञ्चममस्ति अपादानम् इति। पुनः षष्ठकारकमस्ति अधिकरणम् इति। एवं कृत्वा कारकाणि षड् भवन्ति। किन्तु एकं पृथक्तया अपि उच्यते सम्बन्धकारकम्। सम्बन्धकारकमपि क्वचित् अस्माभिः अङ्गीक्रियते, किन्तु संस्कृते षड्कारकाणि, सम्बन्धमपि स्वीकुर्मः क्वचित् हिन्द्याम् इत्यादिषु। इदानीम् एकं वाक्यं रचयामः, नाम सर्वाणि कारकाणि उपयुज्य एकं वाक्यं। तत्र शब्दविभक्तयः सन्ति वयं जानीमः, विभक्तियोजनपूर्वकं वाक्यरचनां कुर्मः। कथं वाक्यरचना भवति इति अवगच्छामः। प्रथमा विभक्ति, द्वितीया विभक्ति, तृतीया विभक्ति, चतुर्थी विभक्ति, पंचमी विभक्ति, षष्ठी विभक्ति, सप्तमी विभक्ति, एवं विभक्तयः सन्ति। इदानीं रामशब्दं स्वीकुर्मः, सर्वत्रापि रूपाणि पश्यामः। रामः, रामं, रामेण, रामाय, रामात्, रामस्य, रामे इति एकस्तम्भस्य रूपाणि मया उक्तानि। द्वितीयस्तम्भस्य रूपाणि वयं पश्यामः, रामौ, रामौ, रामाभ्यां, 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 रामयोः, रामयोः इति द्वितीयस्तम्भस्य रूपाणि मया उक्तानि। तृतीयस्तम्भस्य अपि रूपाणि वदामि यथाक्रमेण, रामा सर्वादौ, रामाः, रामान्, रामैः, रामेभ्यः, रामेभ्यः, रामाणां, रामेषु, एवम् अन्तिमस्तम्भस्य अपि रूपाणि मया उक्तानि। एवं कृत्वा रूपाणि भवन्ति रामशब्दस्य सप्तसु विभक्तिषु, एकवचने, द्विवचने, बहुवचने च। एकवचने उक्तवान्, द्विवचने उक्तवान्, बहुवचने उक्तवान्। एवमेव अस्माभिरपि सर्वैः छात्रैः अभ्यासः कर्तव्यः। बालकशब्दस्य अभ्यासं कुर्वन्तु, हरिशब्दस्य अभ्यासं कुर्वन्तु, गुरुशब्दस्य अभ्यासं कुर्वन्तु। यदा अभ्यासः क्रियते तदा अवश्यं भाषाव्यवहारः शुद्धः, दृढः च भवितुम् अर्हति बालकः। इदानीं सर्वासां विभक्तीनां प्रयोगपूर्वकम् एकं वाक्यं वयं पश्यामः, बालकः ज्ञानाय पुराणलेखकस्य जीवनकथाम् उपनेत्रेण शिक्षकात् विद्यालये पठति। कश्चन बालकः अस्ति, ज्ञानाय पुराणलेखकस्य इत्युक्ते व्यासस्य जीवनकथां पठति। कथं पठति? उपनेत्रेण, नेत्रे नस्थ शिक्षकात्, नेत्रे समीचीने नस्थ शिक्षकात् विद्यालये, विद्यालये उपविश्य पठति। एवं कृत्वा सर्वविभक्तीनां प्रयोगपूर्वकम् अन्यानि अपि वाक्यानि लेखनीयानि। यदा अन्येषाम् अपि वाक्यानां वयं प्रयोगं कुर्मः तर्हि अवश्यं संस्कृतम् अस्माकं मुखे आगमिष्यति, अस्माकं व्यवहारे आगमिष्यति। यथा लिखति, बालकः पत्रं लिखति, वदति, पश्यति, एवम् अन्यन्य क्रियापदानि, अहं त्रीणि क्रियापदानि उक्तवान्, तदनुरोधेन अस्माभिः वाक्यरचना करणीया। इदानीं कारकविभक्ते नियमान् आधारीकृत्य कानिचन वाक्यानि पश्यामः, यथा गृहं परिता, परितः वृक्षाः सन्ति। परितः योगे द्वितीया विभक्तिः भवति, अस्माभिः अवगन्तव्यं। परितः उभयथा, सर्वतः योगे द्वितीया विभक्तिः भवति। यथा गृहं परितः वृक्षाः सन्ति, वनं परितः तडागः अस्ति, विद्यालयं परितः वृक्षाः सन्ति, एवं
भिन्नभिन्न परितः पदम् एतत् समानम् अत्र गृहम् इत्यस्य स्थाने अन्यानि अपि पदानि योजनीयानि, तदा वाक्यरचनां कुर्मः अवश्यं वयं शुद्धतया वक्तुं शक्नुमः. गृहं परितः, विद्यालयं परितः, संस्थानं परितः, समीचीनम्. एवं वयं व्यवहारं कुर्मः. द्वितीयं वाक्यं वयं पश्यामः. धनं विना कार्यं न भवति. धनं विना, धनं विना, वस्त्रं विना कार्यं न भवति, यानं विना कार्यं न भवति, किमपि किमपि वाक्यानि विना योगे द्वितीया, तृतीया, पञ्चमी इति विभक्तयः भवन्ति इति अवगन्तव्यं. शनैः शनैः वयम् अवगमिष्यामः. विना योगे द्वितीया अवश्यं भवति इति अवगच्छेयुः. तस्मै मोदकं रोचते. इदानीं चतुर्थी विभक्ति, रुच्यर्थानां प्रियमाणम् इति रुच् रोचते इत्यत्र एत रुचिधातोः प्रयोगे तस्मै इति चतुर्थी. तस्मै मोदकं रोचते. बिडालात् मूषकः बिभेति. भीधातो योगे पञ्चमी. बिडालात् मूषकः बिभेति. कस्मात् बिभेति? बिडालात् मूषकः बिभेति. रामस्य पुत्रः लवः, सम्बन्धे षष्ठी. रामस्य पुत्रः, कस्य पुत्रः लवः? रामस्य पुत्रः लवः, षष्ठी. एवं रामे गुणः, कस्मिन् गुणाः सन्ति? रामे गुणाः सन्ति. एवं लघु लघु वाक्यानि निर्मेयाणि. एवं कृत्वा अन्यानि अपि वाक्यानि वयं निर्मातुं शक्नुमः. इदानीं शत्रिप्रत्ययस्य प्रयोगाभ्यासमपि किञ्चित् वयं कुर्मः. एत अयं प्रत्ययः तात्कालिकवर्तमानकाले भवति. पठन् बालकः उत्तमः. यः पठन् अस्ति, पठनं कुर्वन् अस्ति तात्कालिकरूपेण, पठन् बालकः उत्तमः अस्ति. तथैव पठन्तं बालकम् आह्वयतु. कं बालकम् आह्वयतु? पठन्तं बालकम् आह्वयतु. पठता बालकेन सह अहं गमिष्यामि. केन बालकेन सह अहं गमिष्यामि? पठता बालकेन सह अहं गमिष्यामि. पठते बालकाय स्वीहयति. एवं कृत्वा चतुर्थी विभक्तेः प्रयोगं कर्तुं शक्नुमः. एवमेव पठतः बालकात् पुस्तकं स्वीकरोति. कस्मात् बालकात् पुस्तकं स्वीकरोति? पठतः बालकात् पुस्तकं स्वीकरोति. सर्वासु विभक्तिषु एकवचन, द्विवचन, बहुवचने कर्तुं शक्नुमः. अत्र केवलं दृष्टान्तत्वेन एकवचनस्य प्रयोगं वयं दर्शितवन्तः. पठतः बालकस्य सः सखा. एवमेव पठति बालके विश्वसिमि. पठति बालके विश्वसिमि. तत्र मम यः बालकः पठन् अस्ति तस्मिन् बालके मम विश्वासः अस्ति. एवं हे पठन् बालक अत्र एहि. एवं कृत्वा वयं शत्रिप्रत्ययान्तस्य अपि सर्वत्रापि प्रयोगं कर्तुं शक्नुमः विशेषणरूपेण. एवमेव सानच प्रत्ययस्य प्रयोगाभ्यासमपि वयं पश्यामः. वर्धमानः जलप्रवाहः पिहितिं जनयति. जलं वर्धते, तर्हि जलप्रवाहः कीदृशः? वर्धमानः अस्ति. सः किं करोति? भीतिं जनयति. एवमेव वर्धमानं जलप्रवाहं पश्यतु. किं पश्यतु? वर्धमानं जलप्रवाहं पश्यतु. एवमेव वर्धमानेन जलप्रवाहेण जनाः भीताः. कस्मात् भीताः? अथवा केन भीताः? जलप्रवाहेण भीताः. वर्धमानाय जलप्रवाहाय जनः कुप्यति. जनः कस्मै कुप्यति? वर्धमानाय जलप्रवाहाय जनाः कुप्यति. एवं वर्धमानात् जलप्रवाहात् को वा कम्बात्रायेत. कस्मात् कम्बात्रायेत? वर्धमानात् जलप्रवाहात्. इदानीं पञ्चम्यः प्रयोगः, षष्ट्या प्रयोगः. वर्धमानस्य जलप्रवाहस्य कारणं वृष्टेः आधिक्यम्. वृष्टेः आधिक्यं किमर्थमस्ति? जलप्रवाहस्य कारणं किमस्ति? वृष्टेः आधिक्यम्. अधिकवृष्टिः जायते, अतः जलप्रवाहः वर्धते. वर्धमाने जलप्रवाहे महावृक्षः पतितः. कश्चन महावृक्षः आसीत् पुरातनः, जलप्रवाहे महावृक्षः पतितः. वर्धमान जलप्रवाह विनम. सम्बोधने वयं वदामः वर्धमान जलप्रवाह विनम. सामान्यविशेषणपरिज्ञानमपि वयं कुर्मः. इदानीं पश्यामः. उत्तमः बालकः, उत्तमा बालिका, उत्तमं मित्रम्. यल्लिङ्गं यदवचनं या च विभक्तिः विशेष्यस्य तल्लिङ्गं तद्वचनं सा च विभक्तिः विशेषणस्यापि. इदानीं पुल्लिङ्गे अस्ति, तर्हि पुल्लिङ्गे नपुंसकलिङ्गे, तर्हि नपुंसकलिङ्गे स्त्रीलिङ्गे विशेषणमपि तद्वदेव भवति इति अवगन्तव्यम् अस्माभिः. उत्तमं बालकम्, उत्तमां बालिकाम्, उत्तमं मित्रम्,
उत्तमेन बालकेन, उत्तमया बालिकया, उत्तमेन मित्रेण, एवमेव सर्वासु विभक्तिषु वयं विभागं प्रयोगं च कर्तुं शक्नुमः। प्रत्ययज्ञानविषये अपि किञ्चित् चर्चयामः। केचन भवन्ति सुप्रत्ययः, तिङ्प्रत्ययः अष्टादश भवन्ति, एकविंशति सुप्रत्ययः, अष्टादश तिप्रत्ययः, कृत्प्रत्ययः अनेके भवन्ति, तत्र भागद्वयं कृत्यप्रत्ययः कृतप्रत्ययः च, कृत्यप्रत्ययः भावे कर्मणि च भवन्ति। पुनः तद्युतप्रत्ययः बहवः सन्ति, बहुषु अर्थेषु भवन्ति। कृतप्रत्ययः धातोः भवन्ति, तिप्रत्ययः धातोः भवन्ति, सुप्रत्ययः प्रातिपदिकैः भवन्ति, प्रातिपदिकेभ्यः भवन्ति। तद्धितप्रत्ययाः सर्वत्रापि, ये तद्धितप्रत्ययाः वर्तन्ते ते शब्दैः भवन्ति, पदैः। स्त्रीप्रत्ययाः भवन्ति, नाम पुल्लिङ्गान्तं लिङ्गान्तान् शब्दान् स्त्रीलिङ्गे परिवर्तयितुं स्त्रीप्रत्ययाः भवन्ति। आहत्य वयं यदि परिशीलयामः तर्हि अस्मिन् पाठे कथं व्याकरणस्य पुनश्च व्यवहारस्य कथं प्रपञ्चः अस्ति, कथं संस्कृतव्यवहाराय भिन्नभिन्नपदानां वयम् उपयोगं कर्तुं शक्नुमः, कथम् अस्माकं भाषाकौशलं वर्धयितुं शक्नुमः, कथं जनैः साकं व्यवहरितुं शक्नुमः, उत्तमेन बालकेन कार्यं कृतम्, उत्तमाय बालकाय कार्यं करोमि, उत्तमात् बालकात् धनम् आनयामि, उत्तमस्य बालकस्य ज्येष्ठः अस्मि, उत्तमे बालके गुणः सन्ति, एवम् उत्तमे, एवमेव उत्तमायै बालिकायै धनं ददामि, उत्तमायाः बालिकायाः धनम् आनयामि, उत्तमायां बालिकायां गुणः सन्ति, एवं कृत्वा वयं व्यवहारं कुर्मः, उत्तमायाः बालिकायाः ज्येष्ठः अस्मि, एवं विशेषणरूपेण वयं प्रयोगं कर्तुं शक्नुमः। शनैः शनैः यल्लिङ्गं यदवचनं या च विभक्तिविशेष्यस्य, तल्लिङ्गं तदवचनं सा च विभक्तिविशेष्यविशेषणस्यापि, एवं कृत्वा वयं यदा व्यवहारं कुर्मः शनैः शनैः संस्कृतस्य आरम्भं कुर्मः। लघुलघुवाक्यानि व्यावहारिकवाक्यानि आदौ यदा वदामः सर्वैः साकं सर्वदा वदामः तदा अवश्यम् अस्माकं व्यवहारे संस्कृतमागमिष्यति, वयं शनैः शनैः संस्कृतव्यवहारदक्षः पटवः च भविष्यामः। इत्यैव उक्त्वा अत्रैव विरमामः। धन्यवादः, नमस्कारः।